श्री संकटमोचन हनुमान स्तोत्र सिंदूरपूर रुचिरो बलवीर्य सिंधु बुद्धि प्रभाव निधिरद्भुत वैभव श्री दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलंघित महार्णव पौरुषश्री लंकापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथिता ऋचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित सौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छित सिद्धिवृद्धिं सम्मोदक प्रिय उपेति परम प्रहर्षं रामायण श्रवणतः पठतां शरण्यः श्री भारत प्रवर युद्धरथोद्धत श्रीः पार्थेककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्ष भरणः शरणं ममास्तु जंघाल जंघ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्रीः प्राकंपनिर्विभुरुन्दं चतुर्भुतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरंभवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पंचाननोपनयतां विपदोधिदेशम् उद्यत भानुसहस्र सन्निभतनुः पीताम्बरालंकृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवर्तोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाच भयनाशन मामयादि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचन स्तोत्रं शंकराचार्य भिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिंदूरपूर रुचिरो बलवीर्य सिंधुः बुद्धि प्रभाव निधिरद्भुत वैभव श्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलंघित महार्णव पौरुषश्रीः लंकापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथिता ऋचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः
द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवस्त्रीः प्राकम्पनिर्विभुरुन्दं चतुर्भुतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणां महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः
पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवस्त्रीः प्राकम्पनिर्विभुरुन्दञ्चतुभूतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशाम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणां महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवस्त्रीः प्राकम्पनिर्विभुरुन्दञ्चतुभूतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवरप्रसादः
वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशाम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुन्दञ्चतुभूतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशाम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं
हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुन्दं चतुर्भुतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो
वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः। संकष्टमोचनस्तोत्रं शंकराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम्। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवस्त्रीः प्राकम्पनिर्विभुरुन्दं चतुर्भुतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शंकराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः
लंकापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथिता ऋचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित सौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छित सिद्धिवृद्धिं सम्मोदक प्रिय उपेति परं प्रहर्षं रामायण श्रवणतः पठतां शरण्यः श्री भारत प्रवर युद्धरथोद्धत श्रीः पार्थेककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्ष भरणः शरणं ममास्तु जंघाल जंघ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्रीः प्राकम्पनिर्विभुरुन्दं चतुर्भुतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरंभवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोधिदेशाम् उद्यत भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्ष्यः पिशाच भयनाशन मामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्य दीर्घ सुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचन स्तोत्रं शंकराचार्य भिक्षुणां महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्घित महार्णव पौरुषश्रीः लंकापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथिता ऋचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित सौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छित सिद्धिवृद्धिं
सम्मोदक प्रिय उपेति परम प्रहर्षम् रामायण श्रवणतः पठतां शरण्यः। श्री भारत प्रवर युद्ध रथोद्धत श्रीः पार्थेककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्ष भरणः शरणं ममास्तु। जंघाल जंघ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्रीः प्राकंपनिर्विभुरुन्दं चतुर्भुतये नः। सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरंभवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पंचाननोपनयतां विपदोधिदेशम्। उद्यत भानुसहस्र सन्निभतनुः पीताम्बरालंकृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः। श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्य दीर्घ सुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति। स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः। संकष्टमोचन स्तोत्रं शंकराचार्य भिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम्। सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णव पौरुषश्रीः लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित सौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छित सिद्धिवृद्धिं सम्मोदक प्रिय उपेति परं प्रहर्षम् रामायण श्रवणतः पठतां शरण्यः। श्री भारत प्रवर युद्ध रथोद्धत श्रीः पार्थेककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्ष भरणः शरणं ममास्तु। जंघाल जंघ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्रीः
प्राकम्पनिर्विभुरुन्दञ्चतुभूतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशाम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभोः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणां महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनार्तिदावदहनो वरदो वरेण्यः संकष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजितां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपेति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुन्दञ्चतुभूतये नः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशाम् उद्यदभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निस्पिष्टरक्षो गणः संवरतोद्यतवारिधोद्धतरवः प्रोच्चैर्गदा विभ्रमः
श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपध्वञ्जनः रक्ष्यः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभो स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनममङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणां महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम्।